हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 31तमं दिनम्। तत्र कर्मयोगप्रकरणस्य आरम्भं वयं कृतवन्तः। तत्र आदौ कर्मयोगमहिमा तत्र उच्यते, ततः परं कर्मयोगस्वरूपं तत्र भवति इति दृष्टम् अस्माभिः। आदौ तत्र शास्त्रविभागः तत्र कृष्णेन कृतः, यत्र तेन उक्तं एतावत्पर्यन्तं यद् मया उक्तं प्रोक्तं तद् साङ्ख्यविषये वर्तते इति सः उक्तवान्। तथैव इतः परं योगविषये तन्नाम कर्मयोगविषये यदहं वक्ष्यामि तत् शृणु इति सः उक्तवान्। अतः तत्र शास्त्रविभागः कृतः प्रथमम्। पुनः तत्र आरम्भे एव अग्रे किमर्थं कर्मयोगः श्रोतव्यः इति प्रश्नं कुर्मः चेत् अतः एव तत्र प्रथमं कर्मयोगस्य महिमा तत्र उच्यते। तत्र तस्मिन्नेव श्लोके यदि यद् मया उच्यते तेन श्रवणेन कः लाभः इति पृच्छामः चेत् तेन कर्मबन्धः नश्यति, तन्नाम त्वं कर्मबन्धं प्रहास्यसि इति तत्र उक्तं। तत्र कर्मयोगज्ञानेन तत्र कर्मबन्धः एव न भवति इति तत्र तस्मिन्नेव श्लोके तत्र उक्तं। ततः परं तस्मादारभ्य 44तमश्लोकपर्यन्तं तत्र कर्मयोगस्य महिमा एव तत्र भवति। पुनः अग्रे कर्मयोगस्य स्वरूपं तत्र अग्रे भविष्यति। स अयमेव अत्र क्रमः। तथा तत्र 39तमश्लोके क्षम्यतां 44तमे श्लोके पुनः कर्मयोगस्य महिमा उच्यते। कथम् इति चेत् तत्र सामान्य कर्मणः अयं कर्मयोगेन क्रियमाणस्य कर्मणः वैशिष्ट्यं किम् अस्ति इत्यत्र तत्र त्रीणि वैशिष्ट्यानि सः तत्र उपस्थापयति। तत्र प्रथमम् अभिक्रमनाशः न भवति, प्रत्यवायः न भवति, पुनः यदि स्वल्पमपि क्रियते तस्य प्रयोजनम् अवश्यं भवति इति त्रीणि प्रयोजनानि अथवा त्रीणि विशिष्ट विषयान् सः उक्तवान्, त्रीणि। अतः पुनः एतत् सर्वं सामान्ये कर्मणि तद् सर्वं भवति। तत्र यत्किमपि कर्म वयं कुर्मः तत्र अभिक्रमनाशः भवति। सम्पूर्णकर्मकरणात् परं तत्र कर्मणः फलं कदाचित् न भवति। तत्र उदाहरणं कृषिकार्यम् इति। यत्र 6 मासकालं वा 3 मासकालं वा तत्र कार्यं कृत्वा ततः परं वृष्ट्या वा अन्येन केनचित् वा तत्र फलमेव नश्यति। तादृश अभिक्रमनाशः सामान्यकर्मणि भवति, परन्तु अत्र कर्मयोगेन क्रियमाणे कर्मणि तु तथा अभिक्रमनाशः न भवति इति दृष्टं। पुनः प्रत्यवायः अपि न विद्यते। अत्र सामान्यकर्मणि यदि कर्म कुर्मः तत्र किञ्चित् अनिष्टमपि जायेत, अथवा इत्युक्ते सैड् एफेक्ट् अनिष्टं किमपि जायेत, प्रत्यवायः जायते, परन्तु तादृशः प्रत्यवायः अत्र कर्मयोगे न भवति। इत्युक्ते कर्मयोगे नाम कर्मयोगद्वारा यदि कर्म क्रियते तस्य कर्मणः प्रत्यवायः न भवति इति अर्थः। पुनः तथैव तत्र उदाहरणम् औषधम् इति दीयते। औषधम् इत्यत्र कदाचित् औषधं सम्यक् कार्यं कुर्यात् अथवा तत्र विपरीतफलमपि तद् औषधं दद्यात् इति तत्र उदाहरणत्वेन दत्तं। पुनः तत्र सामान्यकर्मणि स्वल्पमपि कर्म इत्युक्ते सम्पूर्णकार्यं तत्र करणीयं, तदानीमेव तत्र फलं लभ्यते। परन्तु यदि स्वल्पं कृत्वा त्यजामश्चेत् सः यत्नः नष्टः एव भवति। अतः परन्तु अत्र कर्मयोगेन क्रियमाणे कर्मणि तु यावत् कार्यं क्रियते तावत् फलं तत्र भवति इति अत्र उच्यते। अतः
इत्युक्ते सर्वथा अपि लाभः एव भवति इति तत्र तात्पर्यम्। अतः अत्र एतेन तत्र कर्मयोगस्य महिमानं सः कृष्णः तत्र वदति इति ज्ञेयम्। इदानीं तत्रैव पुनः अस्माभिः दृष्टं अत्र त्रिधा विभागः क्रियते इति। अत्र सकामधर्मानुष्ठानं पुनः निष्कामधर्मानुष्ठानम् इति दृष्टवन्तः। सकाम नाम अत्र कामम् उद्दिश्य यत्किमपि क्रियते तथा इत्युक्ते ये सकाम अधर्मानुष्ठानं कुर्वन्ति तेषां स्वभावः अयमेव भवति यत्र ते कामनिवारणार्थं यत्किमपि कर्तुं प्रभवन्ति तद् अत्र धर्मेण वा अधर्मेण वा कथञ्चित् ते तत् कार्यं साधयितुम् इच्छन्ति। पुनः सकामधर्मानुष्ठानम् इत्यत्र तत्रापि कामः विद्यते कामनिवारणार्थं पुनः ते धर्ममार्गेण तत्र साधयितुं ते इच्छन्ति। ते सकामधर्मानुष्ठानं कुर्वन्ति। पुनः निष्कामधर्मानुष्ठानं नाम यत्र तत्र कामः प्रधानः नास्ति तेषाम्। अतः अत्र तेषु कामः नैव विद्यते, तेषां लक्ष्यं भिन्नं भवति, परन्तु ते यथा अन्ये कर्माणि कुर्वन्ति तथैव एते अपि कर्माणि कुर्वन्ति, पुनः धर्ममार्गेण एव। तादृशाः अत्र निष्कामधर्मानुष्ठानं कुर्वन्ति। अतः क्रमः अयमेव दृश्यते। तत्र प्रथमं यः कोऽपि शिशुः अत्र अस्मिन् लोके जन्म प्राप्नोति तत्र प्रथमम् एतादृश प्रभावः एव तत्र दृश्यते, सकामधर्मानुष्ठानमेव दृश्यते। पुनः शिक्षणद्वारा तत्र पुनः सकामधर्मानुष्ठानमार्गे शिशुः नीयते। तथा पुनः तत्र शास्त्रे सर्वत्र सकामधर्मानुष्ठानं तथा निष्कामधर्मानुष्ठानम् इत्येतयोः एव तत्र उपदेशः तत्र दृश्यते। सकाम अधर्मानुष्ठानस्य विषये शास्त्रे महता न दृश्यते इति ज्ञातव्यम्। यतः तेषां तु तत्र शास्त्रे विश्वासः एव न भवति इति कारणेन तत्र तेषां कृते वक्तव्यं किमपि नास्ति। यदि ते अग्रे वर्धनं प्राप्तुम् इच्छन्ति चेत् तत्र पुनः तैः किञ्चित् सकामधर्मानुष्ठानं करणीयमेव इति ज्ञेयम्। एतद्वयं दृष्टवन्तः। पुनः सकामधर्मानुष्ठानम् इत्युक्ते तत् धर्ममार्गेण कामनिवारणार्थं क्रियमाणं कर्म इति ज्ञातव्यम्। पुनः अत्र सकामधर्मानुष्ठानात् निष्कामधर्मानुष्ठानं कथं कर्तुं शक्नुमः इत्युक्ते तत्रैव कर्मयोगः भवति इति दृष्टवन्तः। अत्र कर्मयोगः इत्युक्ते संक्षेपेण वक्तव्यं चेत् तत्र निष्कामेन कर्म करणीयम् इत्येव तत्र तात्पर्यं वस्तुतः। अत्र निष्कामशब्दस्य कः अर्थः इति एतत् वयम् अग्रे पश्यामः। निष्कामेन नाम अत्र कर्मणः फले अस्पृहता इति, अप्रीतिः अस्पृहता इति तत्र तात्पर्यं तावत्। परन्तु तत्र फले अस्पृहता इत्युक्ते का इत्युक्ते तत्र पुनः विषयः अग्रे वर्तते, तदग्रे पश्यामः। परन्तु अत्र किं तात्पर्यं तु इदमेव, निष्काम कर्म करणीयम् इत्येव तत्र तात्पर्यम्। तत्र कर्मफलस्य अपेक्षा न करणीया इति तत्र तात्पर्यम्। ततः परं यदि निष्कामधर्मानुष्ठानं कुर्वन्ति जनाः, ततः परं तेषां मार्गः कथं भवति इति चेत् तत्र एव ज्ञानयोगेन तत्र मोक्षप्राप्तिः तेषां भवति। तत्र ज्ञानयोगः इत्यत्र श्रवणं मननं निदिध्यासनम् इत्येव इत्येतत् सोपानत्रयं तत्र भवति इति दृष्टवन्तः। अस्तु, अत्र कर्मयोगः इत्यस्य पदपरिचयं वयं दृष्टवन्तः। अत्र कर्म एव योगः इति कर्मयोगः अत्र योगशब्दस्य साधनार्थः स्वीकृतः। अतः कर्म इति साधनम्, अतः कर्मयोगः इत्यत्र कर्म एव साधनम् इति तत्र अर्थः। वस्तुतः कर्मबन्धं कल्पयति वस्तुतः,
परन्तु यथा वज्रं वज्रेण भेद्यते तथा कर्मणा एव कर्मबन्धः नाश्यते इति अत्र उक्तं तावदेव। अतः कर्मयोगशब्दस्य अयमेव अर्थः, कर्म एव अत्र साधनं, तस्मात् बहिरागमनाय इत्येतत् ज्ञातव्यम्। अस्तु, तर्हि अत्र यत् कर्म क्रियते सकामधर्मानुष्ठानम् इत्यत्रापि कर्म क्रियते एव। तत्कर्म किमर्थं क्रियते? तत्कर्म अपि मोक्षप्राप्तये एव तत्कर्मापि क्रियते इति ज्ञातव्यम्। अतः तत्कर्मापि साधनमेव खलु इति प्रश्नः स्यात्। अवगम्यते इति मन्ये। अत्र कर्मयोगः इत्यस्य कर्म एव साधनम् इति अर्थः। तर्हि सकामधर्मानुष्ठानं तर्हि तत्रापि बहूनि कर्माणि क्रियन्ते, परन्तु तत्रापि यद्यपि तद् सकामतया क्रियते तथापि तद् मोक्षनिमित्तमेव आदिमसोपानमेव तत् खलु, तदपि मोक्षसाधनाय एव तत् क्रियते खलु। तर्हि तत्रापि कर्मसाधनमेव भवति खलु इति चेत् आम्, अतः तत्रापि कर्मयोगः इत्येव उच्यते। So this is where you need to understand the karma-yogaha. There are two karma-yogas. The one sakama dharmanusthane kriyamanaha karma-yogaha, nishkama dharmanusthane kriyamanaha karma-yogaha. वस्तुतः अत्र शास्त्रे कर्मयोगः इति वदामश्चेत् निष्कामतया क्रियमाणः कर्मयोगः एव अत्र शास्त्रे उच्यते कर्मयोगशब्देन, परन्तु तत्र सकामतया यत् क्रियते तदपि कर्मयोगः एव भवति इति ज्ञातव्यम्। That is all for today. Thank you all for watching this video online. If you have any questions or suggestions, please post them on the comment section below. And if you like this video, please like and share this video with others. धन्यवादः. वयं पुनः मिलिष्यामः.